यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अधर्मस्य तदात्मानम् सृजाम्यहम् परित्राणाय साधूना विना श्या्रृता धर्म संस्थापना संस्थाथा संभवा युगे युगे जय श्री कृष्ण वसुदेवसुतन् देवं कंसचाडूरमर्दनं देवकी परमानन्दं कृष्णो वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं जय श्रीकृष्ण ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता

सर्गे पिनोपजायन्ते प्रलये भिन्न व्यथन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहं सम्भवः ततो भवति भारत सर्वयोनिषुपान्तेयमूर्तयः सम्भवन्ति आ ्रह्म महदो निरअंबी प्रदिता सजस्तमित गुणा प्रकृतिसंभवाबध्निंति महाबाहो देहे देहि नम व्यय त्र सल्वात्शकमनामय सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानग रजोरागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेया कर्मसङ्गेन देहिनं तमस्त्वज्ञानजौ विद्धि मोहनं सर्वदेहिना प्रमादालस्य निद्राविस्तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजः कर्मणि भारत ज्ञानमावृत्यतुतमः प्रमादे संजयत्युत रजस्तमश्चाभिभूय सत्त्वं भवति भारत रजस्सत्त्वं तमश्चैव तमःत्वं रजस्तथा सर्वद्वारेषु प्रकाश उपजायते ज्ञानै यदा तदा विद्याद्विवृद्धं सत्त्वमित्युत लोभः प्रवृत्तिरारम्भः कर्मणामशमस्पृहा रजष विवृद्धे भरतर्षवा प्रकाश प्रवृतिश प्रमादो मोहय तमशेता निजाते विवृद्धे कु यदा सत्वे प्रवृद्धे तो प्रलययाति यातिहा तदोत्तमविदाल्लोकान् अमलान् प्रतिपद्यते रजसि प्रलयङ्गत्वा कर्मसङ्गिषु जायते तथा प्रलीनस्तमसि मूढयो निषुजायते कर्मण सुकृतस्यावु निर्मलं फलम् रजसस्तु फलं दुःखम् अज्ञानं तमस फलम् सत्त्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवित्तिष्ठा अधो गच्छन्ति तामसाः नान्यङ्गुणेभ्यः कर्तारै यदा द्रष्टान् पश्यति गुणेभ्यश्च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानितानतीत्यत्री देही देहसमुद्भवान् જન્મ જરા મૃત્યુરા દુઃખેતો મૃતમશ્નુ અર્જુન ઉવાચ કૈર્ત ગુણાનેતાતી પ્રભોમા ચાર કથતા સ્ત્રી ભગવાનુવાચ प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीन वदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव नेङ्गते समदुःखसुखः स्वस्थः समलोष्टाश्म काञ्चनः तुल्यप्रिया प्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते मां च योग्यविचारेण भक्तियोगेन सेवते स गुणान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ब्रह्मणो हि प्रतिष्ठाहमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सुब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो म चतुर्दशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवौ व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णौ वन्दे जगद्गुरुं श्रीकृष्णो वन्दे जगद्गुरुं श्री जय श्रीकृष्ण श्रीगुरुचरण सरोजरज मुकुरु सुधारी बरनौ रघुवर बर विमलजसु जोदाय तनु जानिके सुमिरौ पवन कुमार बलबुधि विद्यादेहुमोहि कलेस विकार। जय हनुमान ज्ञान सागर जय कपि सती मुलोकौजागर रामदूत अतुलित बल धामा अञ्जनी पुत्र पवन नामा महावीर विक्रम बजरंगी कुमति निवार सुमति के संगी कंचन बरन वि सुबेसा कानन कुण्डल कुञ्चित केसा हाथ वज्र औ ध्वजा विराजे कान्धे मूज जने ऊष साजे शङ्कर सुवन केसरी नन्दन तेज प्रताप महाजगवन्दन विद्यावान् पुनीयति चातुर राम काज करिवे को आतुर प्रभु चरित्र सुनिवे रसिया राम लखन सीतामन बसिया सी दिखावा विकट रूप धरि लंक जरावा रूप धरि असुर संहारे रामचन्द्र के काज सवारे लायस जीवन लखन जियाए श्री रघुवीर हर लाए रघुपति कीनि बहुत बड़ाई तुम मम प्रिय भरतै समभाई सहसुमरोजस अस कही श्रीपति कंठ लगावे सनकादिक ब्रह्मादि मुनि सा नारद सारद सहित अहिसा जम कुबेर दिख पाल जहाँते कवि को विद उपकार कहा सुप्री बहिकी नाराम मिलाय राजपद दीना तुम्हारो मंत्र विभीषण मान लंकेश्वर है सब जग जाना जुग सहस्र जो जन पर भानु ली लोता ही मधुर पल जानू प्रभु मुद्रिका मेली मुखमाही जलधिलांग गए अचरज नही दुर्गम काज जगत के जेते सुगम अनुग्रह तुम्हारे देते राम दुआरे तुम रखबारे बोतना आज्ञा बिनु पैसारे सब सुखला है तुम्हारी सरना तुम रक्षक काहू तेज संहारो आप तीनों लोग हाँकते भूत पिशाच निकट नहीं आवे महावीर जब नाम सुनावे ना रोग हरे सब पीरा जपत निरंतर हनुमत वीरा संकट ते हनुमान छुड़ावे मन क्रम वचन ध्यान जोलावे सब पर राम तपस्वी राजा दिन के काज सकल तुम साजा और मनोरथ जो कोई लावे सोई अमित जीवन फल पावे जुग पर ताप तुम्हारा है पर सिद्ध जगत उजियारा साधु संत के तुम रखवारे असुर निकंदन राम दुलारे अष्ट सिद्धि नौ निधि के दाता असवर दीन जानकी माता राम रसायन तुम्हारे पासा सदार हो रघुपति के दासा तुम्हारे भजन राम को पावे जन्म जन्म के दुख विसरावे अंतकाल रघु पर पुर जाई जहाँ जन्म हरि भक्त कहाई और देवता न धरई हनुमत से सर्व सुख करई संकट कटे मिटे सब पीरा जो सुमिरे हनुमत बल जय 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 हनुमान गुसाई कृपा कर गुरुदेव की नाई जो सत् पाठ कर कोई छूट बन्दी महा सुख होई, जो यह पढ़े हनुमान चलीसा होय सिद्धि साखी गौरीसा तुलसीदास सदा चेरा की जय नाथ हृदय महडेरा पवन तनय संकट मंगल मूरति रूप लखन सीता सहित हृदय भूप सियावर रामचन्द्र की जय पवन सुत हनुमान की जय उमापति महादेव की जय